पद्मावती अपि सर्वदा सन्नद्धा। पूर्वम् एकवारं दूरवाणी करणीया मां प्रति। ओके अवश्यम् अवश्यम् अवश्यम्। इदानीं न इदानीं हेमर्त्याः वा तद् अभूत् किल? प्रत्यय आम् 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 नारायण इत्यमुम् आम् पृथ्वीरेण। This meeting is being got it. Okay. पृथ्वी रेणुः एतद् वा? आम् आम् चिन्तयामि दशः श्लोकः। पृथ्वी रेणुरणुः पयंसि कणिका पल्गुस्फुलिङ्गो नलः। एवं पठने शार्दूलविक्रीडितं भवति। ज्ञातं वा? पृथ्वी रेणुरणुः पयंसि कणिका पल्गुस्फुलिङ्गो नलः। एवं यदि रागः भवति तर्हि शार्दूलविक्रीडितं छन्दः। यतः यं शैवासमुपासते शिव इति ब्रह्मेति वेदान्तिनः। पृथ्वीरेणुरणः पयंसि कणिका पल्गुस्फुलिङ्गो नलः। एवं रागः यदि भवति तर्हि शार्दूलविक्रीडितं 19 अक्षराणि भवन्ति। 19 अक्षराणि भवन्ति। पृथ्वीरेणुः अणुः पयांसि कणिकाः फल्गुस्फुलिङ्गो अनलः तेजः निश्वसनं मुरुत्तनुतरं रन्ध्रं सुसूक्ष्मं नभः क्षुद्रा रुद्र पितामह प्रभृतयः कीटाः समस्ताः सुरा दृष्टे यत्र सतावको विजयते। तत्र किं व्यत्यासः वर्तते? भूमौ अधूतावधिः किमपि अन्यत् स्यात् तत्र। ओके तत् अहं निष्कासयामि अनन्तरम्। एवं तत् किमपि करोतु भवान्। पदच्छेदम् अहमेव करोमि, द्विवारम् अहमेव वदामि यतः कालः अल्पो वर्तते। पृथ्वी रेणुः अणुः। ज्ञातं वा? पृथ्वी रेणुः अणुः पयांसि कणिकाः फल्गुस्फुलिङ्गः अनलः तेजः निश्वसनं मुरुत् तनुतरं रन्ध्रं सुसूक्ष्मं नभः क्षुद्रा क्षुद्राः रुद्रपितामह प्रभृतयः कीटाः समस्ताः सुराः दृष्टे यत्र सः तावकः विजयते भूमौ अधूतावधिः। तावदेव वा? पदच्छेदं शीघ्रं करोति वा यः कोऽपि? पृथ्वी तत्र किं करणीयं भवति? पृथ्वी इति कट् करणीयं भवति। अत्र किं भवति? सर्वम् एकत्रैव स्थापितं भवति। उपरि यद् लैन् वर्तते तत् कट् करणीयम् आसीत्। पृथ्वी रेणुरणुः रेणुः अणुः पयांसि कणिकाः। एवं वद, शीघ्रं वद। पृथ्वी रेणुः एकः अहमेव वदामि, शृणु। पृथ्वी रेणुः अणुः पयांसि कणिकाः फल्गुस्फुलिङ्गः अनलः तेजः निश्वसनं मुरुत् तनुतरं रन्ध्रं सुसूक्ष्मं नभः क्षुद्राः रुद्रपितामह प्रभृतयः कीटाः समस्ताः सुराः दृष्टे यत्र स तावकः विजयते भूमौ अधूतावधिः इति वर्तते। अधूतावधिः भूमौ सः तावकः सः विजयते। तावकः नाम तादृशः सः भूमौ अधूता अवधिः विजयते। कः विजयते? सः विजयते। कीदृशः सः? तावकः सः विजयते। पुनः कीदृशः? अधूत अवधिः। तस्य अवधिः एव नास्ति। अवधिः नाम किम्? एण्ड्। तस्य अन्तः, अन्त्यः। तस्य अन्तः एव नास्ति। अधूत अवधिः। भूमौ अधूत अवधिः नाम यस्य अन्तः नास्ति तादृशः भगवान् श्रीकृष्णः। ज्ञातं वा? इदानीम् अस्माकम् इदानीं किं भवति? अहं भवामि इदानीम्। अहं कुत्र वसामि? बेङ्गलूरुनगरे मद्गृहे। ज्ञातं वा? एवं देशतः मम अन्त्यमस्ति।
अस्मिन्नेव काले अहं भवामि, शतवर्षानन्तरम् अहं न भवामि, एवञ्च कालतः मम अन्त्यः वर्तते, देशतः इयत्ता परिमाणः भवति, गुणतः परिमाणः भवति मम। परन्तु भगवान् कीदृशः? अवधिः तस्य अधूत अवधिः। अवधिः नाम किं? परिमाणम् अथवा अन्त्यः, इयत्ता परिमाणः, इयान् एव वर्तते इति अवधिः, यस्य अधूत अवधिः, यस्य गुणतः वा देशतः वा कालतो वा यस्य अवधिः नास्ति, सः तादृशः वर्तते। कः? भगवान्। भूमौ भूमौ अधूतावधिः। कः सः? सः नाम कः? भगवान् श्रीकृष्णः। तादृशः भगवान् सः विजयते इति उक्तम्। कुत्र? यत्र दृष्टे सति। यत्र दृष्टे सति नाम यस्मिन् भगवती भगवन्तं स्वीकृत्य, यं भगवन्तं स्वीकृत्य अस्माभिः दृष्टे सति, यदि अस्माभिः विचिन्त्यते तर्हि, अर्थात् भगवन्तं स्वीकृत्य अस्माभिः पृथ्वी मध्ये यद्यद्वर्तते तत् भगवतः दृष्ट्या किं भवति इति यदि आलोच्यते, यदि आलोचनं कुर्मः तर्हि किं भवति? विस्तारदृष्ट्या पश्यन्तु। इदानीं पृथ्वी बहु विस्तृता वर्तते, एवं किल? परन्तु यत्र दृष्टे सति भगवन्तं स्वीकृत्य तस्मिन् विषये इयं पृथिवी कथं भवति? पृथ्वी अणुः रेणुः, अणुः कणः भवति। रेणुः नाम कणः, अणुः अत्यल्पः कणः इव दृश्यते। भगवन्तं समीकृत्य यदि वयं पश्यामः, भगवन्तं स्वीकृत्य यदि तुलनां कुर्मः वयं, तर्हि इयं पृथ्वी अणुः रेणुः भवति। अनन्तरं पयांसि अर्थात् समुद्राः किं भवन्ति? कणिकाः, कणतुल्याः भवन्ति। कश्चन जलबिन्दुः भवति किल, तद्वद् भवति। किं? भगवतः पुरतः एते सर्वे समुद्राः कणायन्ते, कणवदाचरन्ति, अल्पकणवदाचरन्ति। अनन्तरम् अनलः वर्तते, महान् अनलः भवति। कुत्र महान् अनलः भवति? तत्र अरण्यमध्ये कदाचित् महान् अनलः भवति। समग्रं काननम् एव दह्यमानं भवति। कदाचित् आस्ट्रेलिया मध्ये एकवत्सरात् पूर्वं तथैव अभूत्। आस्ट्रेलिया मध्ये महान् दहनः सञ्जातः, वह्निः समुत्पन्नः। तादृशोऽपि वह्निः जगति यत्यत्र वयं वह्निं पश्यामः तत्सर्वम् अपि वह्निं एकीकृत्य एकत्र स्थाप्य यदि वयं पश्यामः तर्हि सः अनलः किं भवति? स्फल्गु स्फुलिङ्गः। फल्गु अत्यल्पः, स्फुलिङ्गः अग्निकणः इव भासते। अत्र अनलः इति इत्यनेन अस्माभिः सूर्योऽपि ग्रहणीयः। यतः सूर्योऽपि सः अनलः एव। अनलगोलकं तत्। सूर्यो नाम कः? अनलगोलकं, वह्निः गोलकं प्रकाशते। अतः सः सूर्योऽपि भगवतः पुरतः फल्गुस्फुलिङ्गायते। अत्यल्पं स्फुलिङ्गवत् आचरति। स्फुलिङ्गो नाम अग्निकणः इति अमरे उक्तम्। अनन्तरम् अनलः तेजः।
सर्वमपि तेजः नाम तत्र सूर्यः सूर्योऽपि फल्गुस्फुलिङ्गः अनलस्तेजः अनन्तरं मरुत् वर्तते मरुत् नाम वायुः महान् वायुः वर्तते परन्तु भगवतः पुरतः दृष्टे यत्र अस्माभिः यदि भगवती दृष्टे सति तत्पुरतः अयं मरुत् निश्वसनम् अस्माकं निश्वासवायुः कियान् परिमाणः भवति तद्वद् भवति मरुदपि अनन्तरं नभः वर्तते नभः नभः नाम किम् आकाशः अथवा आकाशं पुल्लिङ्गेपि वर्तते नपुंसकलिङ्गेपि अयं शब्दः वर्तते इदम् आकाशम् अथवा अयम् आकाशः यद्यपि जगति सर्वत्र व्याप्तः पृथ्वी पुनः आकाशस्य पुरतः अत्यन्तं सूक्ष्मतरा भवति पृथ्वी परन्तु आकाशः सर्वत्र व्याप्तः वर्तते तादृश आकाशोऽपि किं भवति भगवत् दृष्टे यत्र यस्मिन् दृष्टे सति भगवतः साक्षात्कारं यदि भवति अस्माकं तर्हि तत्पुरतः तनुतरं सुसूक्ष्मं रन्ध्रं भवति सूची भवति किल सूची नाम किं पिन् ये सूचीं गृहीत्वा यदि एकत्र पत्रस्य उपरि यदि अस्माभिः रन्ध्रं क्रियते चेत् ज्ञातं वा एवं पत्रं स्वीकृत्य एवं रन्ध्रः तत्र अस्माभिः क्रियते तद् रन्ध्रं कियत् भवति भोः अत्यन्तं सूक्ष्मं भवति किल तदेव भगवती दृष्टे सति अस्माभिः इदं नभः सुसूक्ष्मं तनुतरं रन्ध्रं भवति अर्थात् किम् अनन्तरं वदामि पुनः किम् इति अनन्तरम् इदानीं ब्रह्मादयः देवताः वर्तन्ते देवाः वर्तन्ते ते कथं भवति भगवतः पुरतः क्षुद्राः अत्यन्तम् अल्पाः के रुद्रपितामह प्रभृतयः रुद्रः पितामहः ब्रह्मा प्रभृतयः प्रमुखाः आदयः किं भवन्ति क्षुद्राः भवन्ति अनन्तरं 33 crores सुराः इति अस्माभिः उच्यते 33 कोटि संख्याकाः देवताः इति तत्र ब्रूमः तावन्तोपि सुराः भगवतः पुरतः यस्मिन् भगवति अस्माभिः दृष्टे सति एते सुराः समस्ताः सुराः कीटायन्ते कीटवदाचरन्ति अत्यल्पः कीटः इव दृश्यन्ते दृष्टे यत्र सतावको विजेते अतः उच्यते यस्मिन् दृष्टे सति सः एवम् एते भवन्ति अतः सः भूमौ अधूतावधिः तस्य अवधिरेव नास्ति तादृशः तावकः तादृशः भगवान् श्रीकृष्णः विजयते उत्कृष्ट विजयते नाम इत्यस्य अर्थः कः उत्कृष्टो वर्तते अतः अस्माभिरुच्यते अणोरणीयान् महतो महीयान् यत् अत्यन्तं महत् वस्तु किं जगति भगवानेव सूक्ष्मं वस्तु किं भगवानेव भवति एवञ्च विभिन्न धर्माश्रयत्वं कुत्र वर्तते भगवती वर्तते कुत्रापि जगति विरुद्ध धर्माश्रयत्वं न लभ्यते परन्तु भगवती लभ्यते तदेव उपनिषदि उक्तं दूरात् दूरतरं यत्तु तदेव अन्तिकमन्तिकात् सूक्ष्मात् सूक्ष्मतरं यत्तु तदेव महदोपि महत् अति सूक्ष्मं किं भगवानेव अति महत् वस्तु किं भगवानेव अणोरणीयान् महतो महीयान् दूरात् दूरतरं यत्तु ईशावास्य उपनिषदि उक्तं दूरात् दूरतरं यत्तु काटकेपि वर्तते
दूरे किं वर्तते, अतिदूरे किं वर्तते जगति भगवानेव, अति समीपे कः अस्ति भगवानेव। एवञ्च अस्माकम् इदानीं पश्यतु, मम इदानीं त्रिविक्रमः कुत्र वर्तते, अति दूरे वर्तते, एवं किल, समीपे नास्ति। उभयविध विरुद्ध धर्माश्रयत्वम् अस्मासु न दृश्यते, किन्तु भगवति दृश्यते। अतः सः महान् वर्तते, अतः तमेव शरणं गच्छेत् इत्यत्र तात्पर्यम् अस्य श्लोकस्य। पृथ्वीरेणुरप्रणुः पयंसि कणिका फल्गुस्फुलिङ्गो नलः तेजो निःश्वसनं मरुत्तनुतरं रन्ध्रं सुसूक्ष्मं नभः क्षुद्रा रुद्रपितामह प्रभृतयः कीटाः समस्ताः सुराः दृष्टे यत्र सतावको विजयते भूमावधूतावधिः। एतदेव अर्जुनेन दृष्टम्। यदा विश्वरूपं यदा भगवता प्रदर्शितमस्ति तदानीम् अर्जुनः एतदेव वदति। किं वदति अर्जुनः तदानीं? विश्वरूपं दृष्ट्वा, विश्वरूपाध्यायः कः भगवती भागवत द्वादशे किं वदति? पश्यामि त्वां सर्वतो अनन्तरूप अनन्तबाहूदरवक्त्रनेत्रम्, अनन्तबाहु अनन्त उदरम् अनन्तवक्त्रम् अनन्तनेत्रम् अनन्तबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतो अनन्तरूप लेलिह्यसे तदेवम् उच्यते। अतः सर्वत्र व्याप्तं तद्रूपं भगवतः, अतः एतदुच्यते। दृष्टे यत्र यस्मिन् दृष्टे सति अस्माकं मनसि किं जायते पृथ्वीं दृष्ट्वा इति चेत् अणुः रेणुः इव भासते इयं पृथ्वी। ज्ञातं वा? पयांसि किं भवन्ति, कणिकाः भवन्ति। अनलः अथवा तेजो सूर्यरूप तेजः किं भवति, फल्गुस्फुलिङ्गो भवति। मरुत् किं भवति, निःश्वसनं भवति। नभः किं भवति, सुसूक्ष्मं तनुतरं रन्ध्रं भवति। रन्ध्रवदाय आचरति रन्ध्रायते भगवतः पुरतः। एवं रुद्रपितामह प्रभृतयः किं भवन्ति, अत्यल्पाः भवन्ति। सामर्थ्यदृष्ट्या अत्यल्पाः भवन्ति। तदेव रामायणेपि उक्तं, सुन्दरकाण्डेपि भगवान् हनुमान् एवं वदति। न रामबाणधारणे क्षमा सुरेश्वरा अपि विरिञ्चि शर्वपूर्वक किमु त्वमल्पसारकः। प्रकोपितस्य तस्य कः पुरस्थितो क्षमो भवेत् सुरासुरोरगादिके जगत्यचिन्त्यकर्मणः। प्रकोपितस्य तस्य कः पुरस्थितो, यदि भगवान् श्री रामचन्द्रः कोपितो भवति तर्हि तस्य पुरः कः स्थितो भवति? प्रकोपितस्य तस्य कः पुरस्थितो क्षमो भवेत् सुरासुरोरगादिकं जगत्यचिन्त्यकं। सुरा असुरा उरगा इत्यादिकमपि तस्य पुरतः स्थातुं न शक्यते। अतः तदेव रुद्रपितामह प्रभृतयः। एवं सुराः किं कीटाः इव आचरन्ति, कीटायन्ते भगवतः पुरतः। पृथ्वी रेणुरणपयांसि पृथ्वी, पृथ्वी पृथ्व्यौ पृथ्व्यः, नदी नद्यौ नद्यः, अणुः अणु अणवः, रेणुः रेणु रेणवः, शम्भुः शम्भु शम्भवः। पयांसि पयः पयसि पयांसि, पयस् शब्दः सकारान्त नपुंसकलिङ्गः, मनस् शब्दः मनः मनसि मनांसि, कणिकः कणिकौ कणिकाः, फल्गुस्फुलिङ्गः फल्गुस्फुलिङ्गः फल्गु फल्गु फल्गुश्च फल्गुश्चासु स्फुलिङ्गश्च अथवा स्फुलिङ्गः। अनलः अनलौ अनलाः, तेजः तेजसी तेजांसि, तेजस् शब्दः मनःशब्दवत्। निःश्वसनं निःश्वसने निःश्वसनानि। मरुत् मरुदौ मरुदः, दकारान्तः पुल्लिङ्गः मरुशब्दः। तनुतरं तनुतरं
अत्यन्तं तनुः तनुतरः तनुतमः भवति, अल्पतरं तनुः तनुतरः तं तनुतरं नपुंसकलिङ्गमपि भवति। सुसूक्ष्मं सुसूक्ष्मे सुसूक्ष्मानि, रन्ध्रं रन्ध्रे रन्ध्राणि, नभः नभसि नभांसि, सकारान्त नपुंसकलिङ्गशब्दः मनस्सु। क्षुद्रः क्षुद्रो क्षुद्राः, रामः रामो रामाः, रुद्रपितामहः प्रभृतयः, रुद्रश्च पितामहश्च, पितामहः प्रभृतिः येषान्ते पितामहः प्रभृतयः, रुद्रपितामहः प्रभृतयः, रुद्रश्च अथवा रुद्राश्च यदि कल्पान्तरेपि रुद्राः भवन्ति तद्वत्, अथवा रुद्रश्च पितामहश्च रुद्रपितामहो रुद्रपितामहो प्रभृतिः येषान्ते रुद्रपितामहः प्रभृतयः, कीटाः, कीटः कीटौ कीटाः, समस्तः समस्तौ समस्ताः, सुरः सुरौ सुराः, दृष्टे दृष्टं दृष्टे दृष्टानि, अथवा दृष्टः दृष्टौ दृष्टाः, अत्र पुल्लिङ्गः उभयमपि शब्दः वर्तते। दृष्टा दृष्टं दृष्टः इति त्रिलिङ्गे वर्तते। अत्र दृष्टे सप्तमीविभक्ति एकवचनमध्ये रूपं, यत्र यच्छब्दात् तृळप्रत्ययान्तम् अव्ययं सः तौ ते, तावकः तादृशः इत्यर्थः। तावकः तावकौ तावकाः इति भवन्ति। विजयते विजयेते विजयन्ते, ज्ञातं वा? अत्र विशेषः कः? पद्मावती वदतु। हरये नमः। विजयते विजयेते विजयन्ते। हाँ, आत्मनेपदी धातुः। यद्यपि आत्मनेपदी धातुः नास्ति, आत्मनेपदौ जीजये इति धातुः नास्ति, ज्ञातं वा? जयति जयतः जयन्ति, किं तदेव पृष्टं मया। पद्मावती वदतु, किं भवति अतः? वि उपसर्गः मैकित् अतः वि उपसर्गः वर्तते, अतः वदति। करेक्ट, मया पृष्टं किं नाम सूत्रं किं वद इति। तद् ज्ञायते ममापि। वि इति उपसर्गः वर्तते, जीजे इति धातुः वर्तते, अतः आत्मनेपदी आत्मनेपदत्वम् आगतं, ज्ञातं वा? कथं? विपराभ्यां जेः इति सूत्रं। विपराभ्यां जेः, वि परा इति उपसर्गद्वयपूर्वका जीजे इत्यस्मात् धातोः किं भवति? आत्मनेपदत्वम् आगच्छति, अतः पराजयते विजयते इति रूपं सिद्ध्यति। जयतु जयता जयतां जयन्तु इति वक्तव्यं, जयति जयतः जयन्ति, परन्तु विजयतु इति न वक्तव्यं। विजयतां विजयेतां विजयन्तां येदतां येदेतां येदन्तां तद्वद् भवति। परन्तु उपसर्गं विना अर्थः समानः। विजय समानः एव प्रायः समानः। जयति नाम उत्कृष्टो वर्तते, विजयते नाम विशेषेण उत्कृष्टो वर्तते, तावदेव। परन्तु यदि उपसर्गः तत्र प्रश्लिष्टो भवति, आश्लिष्टो भवति, यदि संश्लिष्टो भवति, यदि संपृक्तो भवति, तर्हि किं भवति? आत्मनेपदत्वम् आगच्छति। विजयते विजयेते विजयन्ते, भूमिः भूमि भूमयः, सप्तमी विभक्ति एकवचने रूपम् इकारान्त स्त्रीलिङ्गशब्दः, मतिः मति मतयः। अधूता अवधिः, दूता अवधिः येन सः अधूता अवधिः, ज्ञातं वा? धूता शब्दः कः? धूता नाम धून् कंपने धातुः, क्षिप्तः, अवधिः क्षिप्तः, धुनोति धुनोति, धूतः तप्रत्यान्त शब्दो भवति, धूतः। पृथ्वीरेणुरणपयांसि कणिका फल्गुस्फुलिङ्गो नलः, तेजो निःश्वसनं मरुत्तनुतरं, रन्ध्रं सुसूक्ष्मं नभः, क्षुद्रा रुद्र पितामह प्रभृतयः, कीटाः समस्ताः सुराः, दृष्टे यत्र सतावको विजयते, भूमो अधूतावधिः, पृथ्वीरेणुरणुः पयांसि कणिकाः फल्गुस्फुलिङ्गो नलः, तेजो निःश्वसनं मरुत्तनुतरं,
रंध्रं सुसूक्ष्मं नभः क्षुद्रा रुद्रपितामह प्रभृतयः कीटाः समस्ताः सुराः दृष्टे यत्र सतावको विदयते भूमौ अदूतावदिः। त्रिवारं मया उक्तं कुतः त्रिविक्रमः वदतु। किं त्रिवारं? श्लोकः त्रिवारं मया पठितः कुतः पद्मावती? I don't know, Acharya. अदृष्ट्वा वक्तव्यं। वदतु। अतः वारं वारं पुनः मया उक्तं कुतः एतद् अदृष्ट्वा इदानीं वदतु। पृथ्वीरेणुरणपयांसिकनिका फल्गुस्फुलिङ्गो नलः तेजो श्वसनं मरुतनुतरां रन्ध्रं सुसूक्ष्मं नभः क्षुद्रा रुद्रपितामह प्रभृतयः कीटाः समस्ताः दृष्टे यत्र सतावको विजयते भूमौ अदूतावदिः। इदानीं वदति ಈಗ पद्मावती वदतु। अन्यः तत्र अन्यः वदति अन्यथा। पृथ्वीरेणुरणुः पृथ्वीरेणुरणुः पयांसि कणिका अर्थं स्मृत्वा वदतु सुलभः भवति। पयांसि कणिकाः फल्गुस्फुलिङ्गो नलः तेजो तेजः अभूत्। अनन्तरं किम् आलोचयतु। तेजो निःश्वसनं मरुत् तनुतरं रन्ध्रं सुसूक्ष्मं नभः क्षुद्रा रुद्रपितामह प्रभृतयः कीटाः समस्ताः सुराः दृष्टे यत्र सतावको विजयते भूमौ अधूतावदिः। अत्र किं कृतम् इदानीम् एतद् वदामि। अत्र अयं कश्चन विशेषः वर्तते भवद्भिः वक्तव्यं। किमिति अत्यन्तं सूक्ष्मरूपेण वक्तव्यं। पद्मावती इदानीं टेस्ट् दीयते। अन्यः वर्तते किल तत्र कः एलिवेटर् वर्तते। अनन्तरम् अन्यः वर्तते। अत्यन्तम् अत्र कश्चन सूक्ष्मविषयः वर्तते। वदतु। अयं कविः किमपि कृतवान् ज्ञातं वा? अहं वदामि। पद्मावती ज्ञातं वा? नैव। अत्र किं कृतवान् कविः? तत्र तैत्तरीय उपनिषदि यद्वक्तं किल तैत्तरीय उपनिषदि यदुक्तं तत् स्वीकृत्य अत्र अयं वदति। तैत्तरीय उपनिषदि किम् उक्तम्? ॐ आत्मन आकाशः सम्भूतः आकाशाद् वायुः वायोरग्निः अग्नेरापः अद्भ्यः पृथिवी पृथिव्याम् ओषधयः ओषधीभ्योऽन्नम् अन्नात् पुरुषः एवं क्रमेण उक्तम्। परन्तु कविः अत्र किं कृतवान्? तत् ट्विस्ट् कृतवान्। प्रथमतः आकाशं नोक्तवान्। आकाशात् अत्र सुसूक्ष्मं नभः इति वर्तते किल अत्र आकाशः वर्तते। आकाशाद् वायुः तद् बैक्वर्ड् मरुतु इति लिखितं। वायोरग्निः तेजः इति लिखितम्। अनन्तरम् अग्नेरापः जलं पयांसि कणिका इत्येव। अनन्तरं पृथिवी। अनन्तरं श्रुतौ कथं वर्तते? प्रथमतः आकाशः परन्तु अन्ते उत्पत्तिः का? पृथिवी। तत् स्वीकृतवान् अयं कविः। पद्मावती ज्ञातं वा मया किम् उक्तमिति? Yes, I think so. Yes, you got it, no? Yes. आकाशाद् श्रुतिः किं वदति? आकाशाद् वायुः वायोरग्निः अग्नेरापः अद्भ्यः पृथिवी पृथिव्याम् ओषधयः एवमुक्तम्। अयमपि यथैव कृतवान्। आत्मन आकाशः सम्भूतः आकाशाद् वायुः बैक् सैड् वायोरग्निः अग्नेरापः अद्भ्यः पृथिवी एवं क्रमेण लिखितम् अस्ति। पश्यतु एतत् सर्वं क्रियते कविना।
परन्तु भवान् इदानीं पश्यतु इंग्लिश मध्ये व्याख्यानं वर्तते किल तत् एतत् तत्र अस्ति वा अयम् एतः विषयः इदानीं सद्यः अन्वेष्टुं न भवतु शक्नोमि। अनन्तरं दृष्ट्वा वदतु आमामाम् ज्ञातं वा अनन्तरं द्रक्ष्यामः। बद्धेनाञ्जलिना नतेन शिरसा गात्रैः समुन्नो गात्रैः सरोमोद्गमैः कण्ठेन स्वरगद्गदेन नयनेन उद्गीर्ण बाष्पाम्बुना नित्यं त्वच्चरणारविन्दयुगलत् ध्यानामृतास्वादिनाम् अस्माकं सरसीरुहाक्ष सततं सम्पद्यतां जीवितम् बद्धेनाञ्जलिना नतेन शिरसा गात्रैः सरोमोद्गमैः एवं रागः भवति चेत् किम् सूर्याश्वैर्तजस्तथा स गुरवः शार्दूलविक्रीडितम् बद्धेन अंजलिना नतेन शिरसा गात्रैः सरोमोद्गमैः कण्ठेन स्वरगद्गदेन नयनेन उद्गीर्ण बाष्पाम्बुना नित्यं त्वच्चरणारविन्दयुगलध्यानामृतास्वादिनाम् एकमेव पदम् अस्माकं सरसीरुहाक्षा सततं जीवितं सम्पद्यताम् इति इदानीं कविः पृच्छति भो सरसीरुहाक्षा सरसीरुहम् अक्षिणी अक्षीणी सरसीरुहं सरसीरुहे सरसीरुहाणि सरसीरुहे इव अक्षिणी यस्य सः सरसीरुहाक्षः तत्सम्बुद्धौ हे सरसीरुहाक्ष सरः सरसी सरांसि सरसी इति वर्तते सरोवर मध्ये जायते किं सरसी पद्मं सरसी सरसी रोहति रोहति रोहतः रोहन्ति अतः सरसी रोहति इति सरसीरुहः रोहति रोहतः सरसी सरस्यां सरसी रोहति रोहतः किं सरसीरुहे सरसीरुहे इव अक्षिणी अक्षि अक्षिणी द्विवचनं यस्य सः सरसीरुहाक्षः तत्सम्बुद्धौ हे सरसीरुहाक्ष अत्र पृच्छति कृष्णं प्रति हे सरसीरुहाक्ष अर्थात् कमलनयन इत्येव अर्थः हे कमलनयन अस्माकं जीवितं सततं सम्पद्यताम् ज्ञातं वा अस्माकं यत् जीवितं वर्तते जीवनं वर्तते तत् सम्पद्यतां संपदा भरितं भवेत् उत्तमरूपेण अस्माकं जीवनं भवेत् सम्पद्यतां नाम किम् अस्माकं जीवनम् उत्तमरूपेण उत्कृष्टरूपेण सम्पद्यतां भवतु भवतु इत्येव अर्थः ज्ञातं वा अतः किं करोति कविः इदानीम् अस्माकम् अतः सम्पद्यतां किं सम्पद्यतां जीवितं सम्पद्यतां केषां जीवितम् अस्माकं जीवितं कं पृच्छन्ति सरसीरुहाक्षं पृच्छन्ति हे सरसीरुहाक्ष कथं सम्पद्यतां जीवितम् अस्माकं कदा सततं सततम् अस्माकं जीवितं सम्पद्यताम् ज्ञातं वा कीदृशम् अस्माकं नाम त्वच्चरणारविन्दयुगलध्यानामृतास्वादिनाम् अस्माकं कदा नित्यं नित्यं त्वच्चरणारविन्दयुगलध्यानामृतास्वादिनाम् अस्माकं हे सरसीरुहाक्ष कृष्ण कमलनयन अस्माकं जीवितम् अस्माकं जीवनं यद्वर्तते इदानीं भवता एव दत्तम् अस्ति इदं जीवनं परन्तु इदं जीवनं किं भवति नष्टं भवति इदानीं व्यर्थं भवति तद्वत् न भवेत् सम्पद्यताम्
ज्ञातं वा सम्पद्यताम् इदं जीवनम् उत्तमरूपेण इदं सम्पदीक्रियताम् अर्थात् किं किं सम्पत् किं सम्पत् इत्युक्ते सम्पत् धनम् नाम ऐश्वर्यम् ऐश्वर्यं धनम् ऐश्वर्यं प्रभुत्वं कीदृशम् ऐश्वर्यम् इदानीम् उत्तमजीवनं भवेत् अर्थात् भगवद्भक्तिभरितं भवेत् जीवनं तदेव सम्पत् इदानीं भक्तिरेव सम्पत् तादृशभक्तियुक्तजीवनम् अस्माकं सततं भवेत् कीदृशं अस्माकं नाम कीदृशाम् अस्माकं त्वच्चरणारविन्दयुगल ध्यानामृतास्वादिनम् अस्माभिः किं क्रियते प्रतिदिनं तव चरणौ चरणौ त्वच्चरणौ एव अरविन्दे अरविन्दयुगलम् इव त्वच्चरणारविन्दयुगलं तव चरणं त्वच्चरणं कथं वर्तते अरविन्दयुगलमिव अरविन्दयुगलमिव त्वच्चरणारविन्दयुगलं त्वच्चरणारविन्दयुगलस्य ध्यानं ध्यानमेव ध्यानं च तत् अमृतं च ध्यानामृतं ये आस्वादयन्ति ते ध्यानामृतास्वादिनः तेषां त्वच्चरणारविन्दयुगल ध्यानामृतास्वादिनाम् अस्माकं इत्युक्ते भक्तानां विशेषणं ये भक्ताः कीदृशाः ते भक्ताः नित्यं कदाचित् न नित्यं ते किं कुर्वन्ति भक्ताः त्वच्चरणमेव अरविन्दयुगलमिव वर्तते तादृश अरविन्दयुगलम् इव विद्यमानं त्वच्चरणं स्वीकृत्य निरन्तरं ध्यानं कुर्वन्ति किं तद् ध्यानं कथं वर्तते ध्यानम् अमृतमिव वर्तते तद् ध्यानामृतं तादृश ध्यानामृतस्य आस्वादिनः वर्तन्ते अर्थात् किं सर्वदा ध्याननिमग्नाः भक्ताः तेषाम् अस्माकं सततम् अस्माकं जीवितं सम्पद्यताम् उत्तमरीत्या भवेत् अस्माकं जीवनं सम्पद्भरितं भवेत् लौकिकसम्पत् न आध्यात्मिकसम्पद्भरितं भवेत् इति अत्र पृच्छ्यते ज्ञातं वा अनन्तरं ते किं कुर्वन्ति भक्ताः इति चेत् बद्धेन अञ्जलिना कथं तेषां व्यवहारः कथं भवति अंजलिः नाम एवं करपुट बद्धेन अञ्जलिना एवं अथवा एवं अंजलिः नाम एतत् बद्धाञ्जलिः एवं युक्तं हस्ताः युक्ताः शिरसि निक्षिप्ताः अनन्तरं किं कुर्वन्ति नतेन शिरसा शिरः नमनं कुर्वन्ति अत्र निक्षिप्य शिरसः नमनं कुर्वन्ति नतेन शिरसा अनन्तरं किं कुर्वन्ति सरोमोद्गमैः गात्रैः रोमाणि इति भवति रोमणाम् उद्गमाः ज्ञातं वा अत्र अस्माकं हस्तस्य उपरि उद्गमन्ति तादृश सरोमोद्गमैः गात्रैः नाम शरीरैः ते विस्तीर्णाः शरीरे शरीराणि शरीरेण शरीराभ्यां शरीरैः अथवा देहैः गात्रैः नाम देहैः अर्थात् सर्वदा ते बद्धेन अञ्जलिना नतेन शिरसा भक्त्या ते नमनं कुर्वन्ति किल अतः तेषां देहे रोमाणि उद्गमानि भवन्ति अर्थात् किं रोमाञ्चिताः जनाः अनन्तरं किं कुर्वन्ति स्वरगद्गदेन कण्ठेन अर्थात् तेषां योऽयं कण्ठः वर्तते सः इदानीं स्तोत्रं वक्तुम् आरभन्ते परन्तु तेषां कण्ठः भक्त्या गद्गदयुक्तो भवति पूर्णरूपेण श्लोकमपि ते वक्तुं न प्रभवन्ति कदाचिदेवं भवति
स्वरगद्गदेन कण्ठेन स्वरे यद्गद्गदत्वम् आगच्छति तादृशेन कण्ठेन भवन्ति नयनेन उद्गीर्ण बाष्पाम्बुना बाष्पं नाम किं नेत्रात् यज्जलमागच्छति तद् बाष्पम् इत्युच्यते बाष्पाम्बुना अर्थात् नेत्रेण अंबु आगच्छति जलमागच्छति तत् कथमागच्छति उद्गीर्ण बाष्पाम्बुना अर्थात् गिरति पतति उद्गीर्ण उत्कृष्टरूपेण धाराकाररूपेण अश्रुजलम् आगच्छति तादृशेन नयनेन तेषां नयनं किं भवति तादृशं भवति तादृश नयनेन उद्गीर्ण बाष्पाम्बुना किं कुर्वन्ति नित्यं त्वच्चरणारविन्दयुगल ध्यानामृता स्वादिनम् त्वच्चरणं मनसि कृत्वा ध्यानाख्यम् अमृतं ते आस्वादयन्ति तादृशाः तव भक्ताः वयमेव तादृशाः तद्भक्ताः इति कविः वदति अस्माकं पुनः हे सरसीरुहाक्ष एतावत् क्रियते किल अतः अस्माकं जीवितं सम्पद्यतां नाम किं सम्पत्सहितो भवेत् जीवनं सम्पत्सहितं भवेत् जीवनं सम्पत् कीदृशं भवति अर्थात् नाम उत्कृष्टं सम्पत् भक्ति सम्पद्युक्तो भवेत् तथा भवति अथवा अथवा किं भवति अस्माकं जीवितं सम्पद्यतां नाम सम्पद्युक्तं भवत् अस्माकं जीवितं किं तत् सम्पत् नाम मोक्षाख्य सम्पत् स्यात् मोक्षाख्य सम्पत् सहितं भवेत् अस्माकं जीवितम् अनन्तरं देहत्याग अनन्तरम् इति वदति बद्धेनाञ्जलिना नतेन शिरसा गात्रैः सरोमोद्गमैः कण्ठेन स्वरगद्गदेन नयनेन उद्गीर्ण बाष्पाम्बुना नित्यं त्वच्चरणारविन्दयुगल ध्यानामृतास्वादिनाम् अस्माकं सरसीरुहाक्ष सततं सम्पद्यतां जीवितम् इति वदति एतद् गरुडपुराणे उक्तं भागवते अपि उक्तं प्रह्लादः एतद् वदति प्रह्लादः किं करोति स्म तदा तदा प्रह्लादः किं करोति स्म उच्चस्वरेण सह किं वदति स्म त्रिविक्रमः मया उच्यते किल सर्वदा किं न स्मरामि श्लोकं परन्तु अर्थं स्मरामि पद्मावती मया किम् उच्यते वारं वारं हरे नमः तदुच्यते एतदेव तदा तदा प्रह्लादः किं करोति स्म यदा सुप्तः भवति प्रह्लादः रात्रौ झटिति उत्थाय एकदैव हरे नमः इति बाष्पाम्बुना नयनेन सः हरे नमः इत्युक्त्वा अनुक्षणं ध्यानमग्नो भवति प्रह्लादः अनन्तरं किं स्वरगद्गदेन कण्ठेन वदति सः पूर्णरूपेण वक्तुं न शक्यते तस्य कण्ठेन स्वरगद्गदेन नयनेन उद्गीर्ण बाष्पाम्बुना गात्रैः सरोमोद्गमैः नतेन शिरसा बद्धेन अञ्जलिना नित्यं त्वच्चरणारविन्दयुगल ध्यानामृतास्वादिनां प्रह्लादादीनाम् इव अस्माकम् अपि तथा भवेत् तदानीं यदा अस्माकं तथा भवति तदानीम् अस्माकमपि भवान् सततम् अस्माकं जीवितं तत्र अस्माकं जीवितं सततं सम्पद्यतां भक्तियुक्तं भवेत् जीवितम् ज्ञातं वा शिवसुन्दरम् अतीव सुन्दरम् ये प्रह्लादः एवमेव वर्तते सप्तमस्कन्धे भागवते एतदेव उच्यते नायमात्मा प्रवचनेन लभ्यः न मे दयानैकवृणते तेन लभ्यः तस्यैषात्मा विवृणते तनुं स्वां
यस्य देवे परा भक्तिः यथा देवे तथा गुरु स्येते कथिता ह्यर्थः प्रदर्शन्ते एतत् महात्मा। सर्वमुक्तं तत्र अतः पाण्डित्यम् अत्यधिकं संस्कृते व्याकरणशास्त्रं ज्ञातं तर्कशास्त्रं ज्ञातम् अनन्तरम् अलङ्कारशास्त्रं ज्ञातं वेदान्तशास्त्रं ज्ञातं कस्य सुरेशस्य परन्तु देवः न लभ्यते एतेन न लभ्यते कदा लभ्यते यदा भक्तियुक्तो भवति तदानीं लभ्यते अतः नायमात्मा प्रवचनेन लभ्यः न मेधया न बहुना श्रुतेन त्रिविक्रमः बहु शृणोति नैव आगच्छति शृणोति परन्तु भक्तिः भवेत् तदेव उच्यते अयमेव प्रह्लादः किं वदति विप्रान् द्विषड्गुणयुतात् अरविन्दनाव पादारविन्द विमुखात् शपचं वरिष्ठं मन्ये तदर्पित मनोवचनात्मगेह प्राणपुना सततं न तु भूरिमानः इति प्रह्लादः वदति अतः मया पुनः तद्दिनेपि उक्तं मया अस्माकम् इदानीं शास्त्रज्ञानम् आवश्यकम् एतत् सर्वम् आवश्यकं समीचीनं तर्कशास्त्रे व्याकरणशास्त्रे सर्वत्र पाण्डित्यं सम्पादितम् अनन्तरं किं करोमि अनन्तरं किं करणीयम् अतः शुकाचार्यः वदति अनन्तरम् अत्यन्तं विनयो भूत्वा विनीतेन मनसा अनन्तरं भागवतस्य कथाः याः सन्ति तासां कथानां निरन्तरं श्रोतव्यम् तत्श्रवणकाले भगवान् मनः अवतरति मनसि अवतरति मनसि यः भगवान् अवतरति तं भगवन्तं स्वीकृत्य तस्यैव ध्यानं कुर्वन् सः पुण्यपुरुषः किं करोति बद्धेनाञ्जलिना न तेन शिरसा गात्रैः सरोमोद्गमैः कण्ठेन स्वरगद्गदेन नयनेन उद्गीर्ण बाष्पाम्बुना नित्यं तच्चरणारविन्दयुगल ध्यानामृतास्वाद्नाम अस्माकं सरसीरुहाक्षसततं सम्पद्यतां जीवितम् अंजलिः अंजलि अंजलयः बद्धः बद्धो बद्धाः तृतीया विभक्तिः बद्धेन अंजलिः अंजलि अंजलयः अंजलिना तृतीया विभक्तिः नतेन नतेन शिरसा इति वर्तते अतः नतं नते नतानि शिरः शिरसि शिरांसि नपुंसकलिङ्गे भवति शिरसा तृतीया विभक्ति एकवचनं नतेन तृतीया विभक्ति एकवचनं गात्रैः तृतीया विभक्ति बहुवचनं गात्रं गात्रे गात्राणि बहुवचनं सरोमोद्गमैः रोमणाम् उद्गमानि रोमोद्गमानि रोमोद्गमानि किं रोमोद्गमैः सहितः सरोमोद्गमः सरोमोद्गमानि तैः सरोमोद्गमैः इति भवति बहुवचनं कण्ठेन कण्ठः कण्ठौ पुल्लिङ्गः स्वरगद्गदेन स्वरेण गद्गदः स्वरगद्गदः तेन तृतीया विभक्ति नयनेन नयनं नयने नयनानि नपुंसकलिङ्गे वर्तते तृतीया विभक्ति एकवचनम् अतः उद्गीर्ण बाष्पाम्बुना बाष्पारे नमः बाष्पं च तत् अम्बुच बाष्पाम्बु अत्र किं भवति इदानीं बाष्पाम्बुना इति वर्तते बाष्पम् इत्यस्य नयनाग आगतं यत् जलं वर्तते तत् जलं बाष्पम् इत्युच्यते ज्ञातं वा अत्र अम्बु इति प्रत्येक शब्दोऽपि वर्तते पुनः अतः किं कुर्मः इदानीं तत्र किं भवति अतः इदानीं बाष्पशब्दस्य किं भवति तदानीं बाष्पं नाम नयनगतं जलं बाष्पं भवति अम्बु पुनः जलमेव तत्र एकस्य शब्दस्य अर्थः लुप्तो भवति तदानीं तत् कविः भक्त्या उक्तवान् तत्र तात्पर्यं न भवति ज्ञातं वा तथा भवति यतः अन्यः यः यदि अर्थ बाष्प अम्बुना इति वर्तते अम्बु नाम जलं बाष्पाम्बु इत्यस्य अर्थः कः
अत्यंत किम् आदरेण अथवा भक्तियुक्तं जलम् इत्यस्मिन् अर्थे तत् पर्यवस्यति अनन्तरम्। यदि शब्दद्वयं प्रयुज्यते तर्हि उभयस्यापि शब्दस्य यदि एकार्थत्वं भवति तर्हि एकः शब्दः किं करोति अर्थान्तरं व्यनक्ति व्यञ्जनाव्यापारेण अर्थान्तरं तद्वदति तथा भवति। अथवा उत्कृष्ट अम्बुना इति बाष्पशब्दस्य उत्कृष्टत्वं लक्ष्यते उत्कृष्टत्वं व्यञ्ज्यते भक्तिभरितत्वं व्यज्यते अथवा तथा उद्गीर्ण बाष्पाम्बुना बाष्पं च तत् अम्बु च बाष्पाम्बु उद्गीर्णं च तत् बाष्पाम्बु च उद्गीर्ण बाष्पाम्बु अथवा उद्गीर्णं बाष्पाम्बु यत्र तद् उद्गीर्ण बाष्पाम्बु तेन उद्गीर्ण बाष्पाम्बुना किं नयनेन तस्य विशेषणं भवति। नित्यम् अव्ययम् त्वच्चरणारविन्दयुगल ध्यानामृतास्वादिनम् उक्तं मया तत् अस्माकं नः षष्ठी विभक्ति एकवचने अस्माकम् इति रूपं सरसीरुहाक्ष उक्तं सततम् अव्ययम् सम्पद्यतां सम्पद्येतां सम्पद्यन्ताम् इति एतद् नामधातुः इति उच्यते ज्ञातं वा धातुः न भवति सम्पद्यतां सम्पद्यतां तथा नामधातुः इत्युच्यते सम्पद्युक्तो भवेत् इत्यस्मिन् अर्थे जीवितं जीविते जीवितानि बद्धेनाञ्जलिना नतेन शिरसा गात्रैः सरोमोद्गमैः कंठेन स्वरगद्गदेन नयनेन उत्कीर्ण बाष्पाम्बुना नित्यं त्वच्चरणारविन्दयुगलध्यानामृतास्वादिनं स्वादिनाम् अस्माकं ये सरसीरुहाक्ष सततं सम्पद्यतां जीवितं हरये नमः इति वदति। श्लोकं वदति वा त्रिविक्रमः? वदतु वदतु। इदानीम् अहं बाध्येनाञ्जलिना नतेन शिरसा गात्रैः सरोमोद्गमैः कण्ठेन स्वरगद्गदेन नयनेन उद्गीर्णबाष्पाम्बुना नित्यं त्वच्चरणारविन्दयुगला ध्यानामृतास्वादिनम् अस्माकं सरसीरुहाक्षसततं सम्पद्यतां जीवितम्। वदतु भवति। बन्ध्येनाञ्जलिना नतेन शिरसा गात्रैः सरोमोद्गमैः तत्रापि तद् विशेषणं भवति। गात्रैः इत्यस्य विशेषणं भवति अतः बहुव्रीहि समासः तत्रापि आश्रयणीयः। कंठेन स्वरगद्गदेन नयनेन बाष्पाम्बुना उद्गीर्ण बाष्पाम्बुना नित्यं त्वच्चरणारविन्दयुगलं ध्यानामृतस्वादिनम् अस्माकं षष्ठी विभक्ति स्वादिनां स्वादिनम् इत्युक्ते द्वितीया विभक्ति एकवचनं भवति। स्वादिनाम् अस्माकं सरसीरुहाक्ष अयमेव व्यत्यासः भवति सर्वत्रापि। बहुवचनसन्दर्भे एकवचनं वदन्ति ते। संस्कृते एतद् न सङ्गच्छते। किं भवति एकवचनम् अन्यत् बहुवचनम् अन्यत्। वयं प्रयत्नशीलः भविष्यामः। भवद्भिः उच्यते इदानीं यतः ज्ञातव्यं न ज्ञायते चेत् तथा भवति। ज्ञातं चेत् बहुवचनं वक्तुं शक्यते। आस्वादिनाम् अस्माकं सरसीरुहाक्ष सततं सम्पद्यतां जीवितं। ज्ञातं समीचीनं। हरे नमः इत्युक्त्वा अहं गच्छामि। आगमनं भवान् एव सूचयतु। हरे नमः। अस्तु, धन्यवादः।